श्री गणपति सहस्रनाम स्तोत्रम्। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदंष्ट्रो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमप्रमोद आनन्दो सुरानन्दो मदोत्कटः हेरम्बस्यम्बरस्यम्बु लम्बकर्णो महाबलः नन्दनालम्पटो भीमः मेघनादो गणञ्जयः विनायको विरूपाक्षो धीरः शूरो वरप्रदः महागणपतिर्बुद्धिप्रियो क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्षो उमापुत्रो घनासनः कुमारगुरु ईशानपुत्रो मूषकवाहनः सिद्धिप्रदः सिद्धिपतिः सिद्धिः सिद्धिनायकः विघ्नोत्तुङ्गभुजो सिंहवाहनो मोहिनीप्रियः कटिकण्ठो राजपुत्रस्य कलः संमितामितः कूष्माण्डगणसम्भूतः दुर्जयो दुर्जयो जयः भूपतिर्भुवनेशश्च भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखः विश्वरूपो निधिर्गृणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मणस्पतिः ज्येष्ठराजो निधिपतिः निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थो सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुसलिलो पूषदन्तभित् उमाङ्गकेळिकुतुकी मुक्तिदः कुलपालकः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यः तदृश्य श्रीपादाहच्चाजिदक्षितः सज्जो जातः स्वर्णभुजः मेखली दुर्निमित्तहृद् दुःस्वप्नहृत्प्रहसनो गुणिनाद प्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खड्गधरो खण्डेन्दुकृतशेखरः चित्राङ्गश्यामदशनो फालचन्द्रश्चतुर्भुजः योगाधिपो तारकस्थो पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गणपतिध्वजी देवदेव स्मर प्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नबलाहकः वराहवदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुः कोपघ्नः शम्भुहास्यभूः शम्भुतेजा शिवाशोकहारी गौरी सुखावहः उमाङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः यज्ञकायो महानानो गिरिवर्षसुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुपृचितिः ब्रह्माण्ड कुम्भचिद्व्योम पालः सख्यशिरोरुहः जगज्जन्मलयोन्मेष निमेषोऽग्न्यर्कसोमदृक् गिरीन्द्रैकरदो धर्मः धर्मिष्ठो सामबृंहितः ग्रहर्षदशनो वाणी जिह्वो वासवनासिकः कुलाचलांस सोमार्कघण्टो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलिको तारकानकः भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोत्कटः व्योमनाभः श्रीहृदयो मेरुप्रष्ठोर्नवोदरः कुक्षिस्तयक्षगन्धर्व किन्नरमानुषः पृथ्वीकटिसृष्टिलिङ्गः शैलोरूदग्रजानुकः पाताळजङ्घो मुनिपत्कालाङ्गुष्ठत्रयीतनुः ज्योतिर्मण्डललाङ्गूलः हृदयालाननिश्चलः हृत्पद्मकर्णिकाशायी। गणसुतः गणपो विटपी बली। यशस्वी धार्मिकः स्वोजा प्रमदा प्रमथेश्वरः। चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः। रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः। तीव्रो शिरोधृतपदः ज्वालिनी मौलिलालितः। नन्दानन्दितपीठश्री भोगदा भूषितासनः। सकामदायिनी पीठस्फुरदुग्रासनाश्रयः। तेजोवति शिरो रत्नः सत्या नित्यवतंसितः। सविघ्ननाशिनी पीठः सर्वशक्त्याम्बुजालयः। लिपि पद्मासनाधारो वह्निधामत्रयालयः। उन्नत प्रपदो गूढ गुल्फ संवृत पार्ष्णिकः। प्लीन जङ्घश्लिष्ट जानु स्थूलो रूप्रोन्नमत्कटिः। भग्नवामरदस्तुङ्ग दक्षिण दन्तो महाहनुः। ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः। स्तम्भकाकार कुम्भाग्रो रत्नमौलिर्निरङ्कुशः। सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान्। सर्पकोटीरकटको सर्पग्रैवेयकाङ्गदः। सर्पकक्षोदराबन्धो सर्पराजोत्तरीयकः। रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः। रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः। श्वेत श्वेताम्बरधरो श्वेतमाल्यविभूषणः। श्वेतातपत्ररुचिरः श्वेतचामरवीजितः। सर्वावयव सम्पूर्णः सर्वलक्षणलक्षिता। सर्वाभरणभूषाढ्यः सर्वशोभा समन्वितः। सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणः। सर्वदैककरस्याजी बीजपूरगदाधरः। इक्षुचापदः शूली चक्रपाणि सरोजभृत्। पासी द्रुतोत्पलशाली मञ्जरी भृतु स्वदन्तभृत्। कल्पवल्लीधरो विश्रुभयदैककरो वशी। अक्षमालाधरो ज्ञानमुद्रावान्मुद्गरायुधः। पूर्णपात्री कम्बुधरो विधूतारि समूहकः। मातुलुङ्गधरो चूतकलिका भृत्कुठारवा। पुष्करस्थ स्वर्णघटी पूर्णरत्नाभिवर्षकः। भारती सुन्दरीनाथ विनायकरति प्रियः। महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोहरः। रमा रमेश पूर्वाङ्गः दक्षिणो मा महेश्वरः। महीवराह वामाङ्गरतिकन्दर्प पश्चिमः। आमोदमोद जननः सप्रमोद प्रमोदनः। समेधित समृद्ध श्री बुद्धि सिद्धि प्रवर्तकः। दत्त सौमुख्य सुमुखः कान्ति कन्दलिताश्रयः। मदनावत्याश्रिताङ्घ्रीकृत वैमुख्य दुर्मुखः। विघ्न सम्पल्लतोपघ्नः सदो निद्रमदद्रवः। विघ्नकृन्निघ्न चरणो द्राविणी शक्ति सत्कृतः। तीव्रा प्रसन्न नयनो ज्वालिनी पालन्तकदृक्। मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः। कामिनी कान्तवक्त्रस्त्रिरधिष्ठितः वसुन्धरः। वसुधारा मनोमोद महाशङ्खनिधि प्रभुः। नमद्वसुमती मौळि महापद्मनिधि प्रभुः। सर्वसद्गुरु संसेव्य शोचिष्केश हृदाश्रयः। ईशानमूर्धा देवेन्द्र शिखः पवननन्दनः। उग्रः प्रत्यग्रनयनो दिव्यास्त्राणाम् प्रयोगवान्। ऐरावतादि सर्वाशा वारणावरणप्रियः। वज्राद्यस्त्र परिवारो गणचण्डमाश्रयः। जयो जय परिवारो विजयो विजयावहः। अजितार्जित पादाब्जः नित्या नित्यवतंसितः। विलासिनी कृतोल्लासः शौण्डी सौन्दर्यमण्डितः। अनन्तानन्तसुखदः सुमङ्गलसुमङ्गलः। इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिनिषेवितः सुभगा संश्रितपद ललिता ललिताश्रयः। कामिनी कामनः काम मानिनी केशिलालितः सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः। गुरुगुप्तपदो वाचा सिद्धो वागीश्वरेश्वरः। नलिनी कामुको वामा रामा ज्येष्ठा मनोरमः। रौद्री मुद्रितपादाब्जः हुम्बीजस्तुङ्गशक्तिकः। विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः। अमृताब्धिकृतावासः मदघूर्णितलोचनः। उच्छिष्टगण उच्छिष्ट गणेशो गणनायकः। सार्वकालिक संसिद्धिः नित्यशैव दिगम्बरः। अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः। अनाविलो प्रतिरथो अच्युतो अमृताक्षरः। अप्रतर्क्योऽक्षयो जय्यो अनाथश्च अनामयः। अमोघसिद्धिरद्वैतो अघोरो प्रतिमाननः। अनाकारोऽभिभूम्यग्निबलघ्नो व्यक्तलक्षणः। आधारपीठ आधार आधाराधेयवर्जितः। आखुवाहनकेत्वासा पूरकाखुमहारणः। इक्षुसागरमध्यस्थः इक्षुभक्षणलालसः। इक्षुचापातिरेकश्री इक्षुचापनिषेवितः। इन्द्रगोपसमानश्री इन्द्रनीलसमद्युतिः। इन्दीवरदलश्यामः इन्दुमण्डलनिर्मलः। इन्द्रप्रिय इडाभाग इडादामेन्दिराप्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशानमौलिरीशान ईशानसुत ईसगः। ईषणत्रयकल्पान्तः ईहा मात्रविवर्जितः। उपेन्द्र उडुभृन्मौलिरुडेरकबलिप्रियः। उन्नतासन उत्तुङ्ग उदरस्त्रिदशाग्रणीः। ऊर्जस्वानुज्वलतनुः ऊहापोह दुरासदः। ऋग्यजुस्साम सम्भूति बुद्धिसिद्धिप्रवर्तकः। ऋजुचित्तैकसुलभः ऋणत्रय विमोचनः। स्वभक्तविघ्ननाशश्च सुरद्विच्चक्तिलोपकृत्। विमुखार्चानां लुप्तश्रीलूता विस्फोटनाशनः। एकारपीठमध्यस्थ एकपादकृतासनः। एजिताखिल दैत्यश्री एजिताखिल संश्रयः। ऐश्वर्यनिधिरैश्वर्य ऐहिकामुष्मिकप्रदः। ऐरम्मदसमोन्मेष ऐरावत विभाननः। ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः। औदार्यनिधिरौद्धत्य दुर्य औन्नत्य विग्रहः। सुरनागानामङ्कुशश्च सुरविद्विषामङ्कुशः। आसमस्तविसर्गान्तपादेषु परिकीर्तितः। कमण्डलुधरः कल्पो कपर्दी कलभाननः। कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः। कदम्बकोरकाकारो कूष्माण्डगणनायकः। कारुण्यदेहः कपिलः कतकोकटिसूत्रभृत्। खर्वो खड्गप्रियो खड्गी खातान्तस्थोऽखनिर्मलः। खर्वाटशृङ्गनिलयो खट्वाङ्गी खदुरासदः। गणाढ्यो गहनो गम्यो गद्यपद्यसुधार्णवः। गद्यगानप्रियो गर्जः गीतगीर्वाणपूर्वजः। गुह्याचाररतो गुह्य गुहागमनिरूपितः। गुहाशयो गुहाभिस्थो गुरुगम्यो गुरोर्गुरुः। घण्टागर्घरिकामाली घण्टकुम्भो घटोदरः। चण्डश्चण्डीश्वरश्चण्डी चण्डेशश्चण्डविक्रमः। चराचरपिता चिन्तामणिचर्वणलालसः। छन्दश्चन्दो वपुश्चन्द दुर्लक्षो चन्द विग्रहः। जगद्यो निर्जगः साक्षी जगदीशो जगन्मयः। जपो जपपरो जप्यो जिह्वा सिंहासन प्रभुः। जलज्जल्लोलसद्दान झङ्कारि भ्रमराकुलः। टङ्कारस्पार संरावानुकारि मणिनूपुरः। तापत्रय निवारी च सर्वमन्त्रैक सिद्धिदः। डिण्डिमुण्डो डाकिनीसो डामरो डिण्डिमप्रियः। ढक्का निनादमुदितो डौको डुण्डि विनायकः। तत्त्वानां परमस्तत्त्वज्ञेयो तत्त्वनिरूपितः। तारकान्तर संस्थानस्तारकस्तारकान्तकः। स्थाणुस्ताणप्रियस्तातास्तावरो जङ्गमो जगत्। दक्षयज्ञप्रमथनो दाता दानवमोहनः। दयावान् दिव्यविभवो दण्डहृद्दण्डनायकः। दन्तप्रभिन्ना भ्रमलो दैत्यवारणदारणः। दंश्रालग्नद्विपघटो देवार्धमृगजागृतिः। धनधान्यप्रतिर्धन्यो धनदो धरणीधरः। ध्यानैकप्रकटो ध्येयः ध्यानो ध्यानपरायणः। नन्द्यो नन्दिप्रियो नादो नदमध्यप्रतिष्ठितः। निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः। परं व्योम परं धाम परमात्मा परं पदः। पूर्णानन्दो परानन्दो पुराणपुरुषोत्तमः। पद्मप्रसन्न नयनो प्रणताज्ञानमोचनः। प्रमाणप्रत्ययातीतो प्रणतात्रिनिवारणः। फलहस्तोपणिपतिः प्रेत्कारपणितप्रियः। बाणार्चिताङ्घ्रियुगलो बाणकेळिकुतूहली। ब्रह्मा ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः। बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः। बृहनादाग्रचीत्कारो ब्रह्माण्डावळिमेखलः। भ्रूक्षेपदत्तलक्ष्मीकः भर्गो भद्रो भयापहः। भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः। मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः। मेखलावान् मन्दगतिः मतिमत्कमलेक्षणः। महाबलो महावीरो महाप्राणमहामनाः। यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः। यशस्करो योगगम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः। रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः। लक्ष्यो लक्ष्यप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः। लास्यप्रियो लास्यपदो लाभकृल्लोकविश्रुतः। वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः। विकर्ता विश्वतश्चक्षु विधाता विश्वतोमुखः। वामदेवो विश्वनेता वज्री वज्रनिवारणः। विश्वबन्धन विष्कम्भधारो विश्वामरप्रभुः। शब्दब्रह्माशमप्राप्तो शम्भुशक्तिगणेश्वरः। शास्ता शिखाग्रनिलयो शरण्यो शिखरीश्वरः। षड्ऋतुकुसुमस्रग्वी षडधारो षडक्षरः। संसारवैद्य सर्वज्ञो सर्वभेषजभेषजः। सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदनः। सिन्दूरितमहाकुम्भ सदसद्व्यक्तिदायकः। साक्षी समुद्रमदनो स्वसंवेद्यः स्वदक्षिणः। स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी। हंसो हस्ति पिशाचीसो हवनो हव्यकव्यभुक्। हव्यो हृतप्रियो हर्षो हृल्लेखा मन्त्रमध्यगः। क्षेत्राधिपो क्षमा भर्ता क्षमा परपरायणः। क्षिप्रक्षेमकरो। क्षेमकरो क्षेमानन्दो क्षोणिसुरद्रुमः। धर्मप्रदोर्धदः कामदाता सौभाग्यवर्धनः। विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। अभिरूप्यकरो वीरः श्रीप्रदो विजयप्रदः। सर्ववस्यकरो गर्भदोषघ्नो पुत्रपौत्रदः। मेधादो कीर्तिदः शोकहारी दौर्भाग्यनाशनः। प्रतिवादिमुखस्तम्भः दुष्टचित्तप्रसादनः। पराभिचारशमनः दुःखभञ्जनकारकः। लवस्त्रुटिः कलाकाष्ठा निमेषो घटिमुहूर्तकः। प्रहरश्च दिवानक्तः अहोरात्र अहर्निशः। पक्षो मासायनो वर्ष युगः कल्पो महालयः। राशिस्तारातिथिरोग्यः वारः कर्ण अंशकः। लग्नो होरा कालचक्रो मेरुः सप्तर्षयः ध्रुवः। राहुर्मन्दः कविर्जीवः बुधो भौमस्य रविः। कालो सृष्टिस्थितिर्विश्वो स्थावरो जङ्गमो जगत्। भूरद्भ्योऽग्निमरुद्व्योमा अहङ्कृत्प्रकृतिः पुमान्। ब्रह्मा विष्णुः शिवो रुद्ररीशशक्तिः सदाशिवः। त्रिदशा पितरः सिद्धाः यक्षाः रक्षाश्च किन्नराः। साध्या विद्याधरा भूता मनुष्याः पशवः खलाः। समुद्राः सरिताः शैलाः भूतो भव्यो भवोद्भवः। साङ्ख्यो पाताञ्जलो योगः पुराणश्च श्रुतिस्मृतिः। वेदाङ्गश्च सदाचारः मीमांसा न्यायविस्तरः। आयुर्वेद धनुर्वेद गान्धर्वो काव्यनाटकः। वैखानसो भागवतो मानुषो पाञ्चरात्रकः। शैवः पाशुपतः कालमुखो भैरवशासनः। शाक्तो वैनायकः सौरो जैनगूर्हकसंहितः। सदसद्व्यक्तरव्यक्तसचेतनरचेतनः। बन्धो मोक्षसुखो भोगः योगः सत्य अणुर्महत्। स्वस्ति हुं रूप षड्रूप खड्ग भ्रुवो स्वधामयः। स्वाहा रूप श्रौ षड्रूपो वौ षड्रूपो वषण्मयः। ज्ञान विज्ञान आनन्दो बोधः संवित्समो यमः। एको एकाक्षरो एक एकाक्षरपरायणः। एकाग्रधीरेकवीरो एकानेकस्वरूपधृत्। द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्विपरक्षकः। द्वैमातुरद्विवदनो द्वन्द्वातीतः द्वयातिगः। त्रिधामा श्रीकरो त्रेता त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तीशस्त्रिलोचनः। चतुर्बाहुश्चतुर्दन्तः चतुरात्मा चतुर्मुखः। चतुर्विधोपायकरो चतुर्विधफलप्रदः। चतुराननसम्प्रीतः चतुर्वर्णाश्रमाश्रयः। चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः। चतुर्धी पूजनप्रीतो चतुर्धीतिथिसम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यो पञ्चकृत्यकृत्। पञ्चाधारो पञ्चवर्णो पञ्चाक्षरपरायणः। पञ्चताळः पञ्चकरो पञ्चप्रणवभाविकः। पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः। पञ्चभक्षप्रियो पञ्चबाणो पञ्चशिवात्मकः। षट्कोणपीठ षट्चक्रधामा षड्ग्रन्थिभेदकः। षडध्वध्वान्तविध्वंसी षडङ्गुलमहाह्रदः। षण्मुखो षण्मुखभ्राता षट्चक्रिपरिवारितः। षड्वैरिवर्गविध्वंसी षड्मूरिभयभञ्जनः। षट्तर्कदूर षट्कर्मनिरतो षड्रसाश्रयः। सप्तपातालचरणो सप्तद्वीपोरुमण्डितः। सप्तस्वर्लोकमकुटः सप्तसप्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षिमण्डितः। सप्तचन्द्रोनिधिः सप्तहोता सप्तस्वराश्रयः। सप्ताब्धिकेडितासारः सप्तमातृनिषेवितः। सप्तच्चदामोदः सप्तचन्दो मुखप्रियः। अष्टमूर्ति ध्येयमूर्तिरष्टप्रकृतिकारणः। अष्टाङ्गयोगफलभुक् अष्टपत्राम्बुजासनः। अष्टशक्तिसमृद्धा श्रीरष्टैश्वर्यप्रदायकः। अष्टपीठोपपीठः श्रीरष्टमातृसमावृतः। अष्टभैरवसंसेव्यः अष्टवन्द्योष्टमूर्तिभृत्। अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविप्रियः। नवनागासनाध्यासी नवविध्यनुशासितः। नवद्वारघनाधार नवधारनिकेतनः। नरनारायणस्तुत्यो नवदुर्गानिषेवितः। नवनाथ महानाथो नवनागविभूषणः। नवरत्नविचित्राङ्गः नवशक्तिशिरोधृतः। दशात्मको दशभुजो दशदिक्पतिवन्दितः। दशाध्यायो दशप्राणो दशेन्द्रियनियामकः। दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः। एकादशादिरुद्रैस्तुतो एकादशाक्षरः। द्वादशोद्दण्डदोर्दण्डः द्वादशाङ्कनिकेतनः। त्रयोदशविधा भिन्न विश्वे देवाधिदैवतः। चतुर्दशेन्द्रप्रभवो चतुर्दशमनप्रभुः। चतुर्दशादिविद्याढ्यो चतुर्दश जगत्प्रभुः। साम पञ्चदशो पञ्चदशी सीतांशु निर्मलः। षोडशाधारनिलयो षोडशस्वरमातृकः। षोडशान्तपदावासो षोडशेन्दुकलात्मकः। सप्त सप्तदशी सप्तदशः सप्तदशाक्षरः। अष्टादशद्वीपपतिरष्टादशपुराणकृत्। अष्टादलौषधिस्रष्टा अष्टादशमविश्रुतः। अष्टादशलिपिव्यष्टिसमष्टिज्ञानकोविदः। एकविंशः पुमान् एकविंशत्यङ्गुलिपल्लवः। चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः। सप्तविंशतितारेशः सप्तविंशतियोगकृत्। द्वात्रिंशद्भैरवादीश चतुस्त्रिंशन्महाह्रदः। षट्त्रिंशत्तत्त्वसम्भूतरष्टत्रिंशत्कशातनुः। नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः। पञ्चाशद्विष्णुशक्तिशो पञ्चाशन्मातृकालयः। द्विपञ्चाशद्वपुश्रेणीस्त्रिषष्ट्यक्षरसंश्रयः। चतुष्षष्ट्यर्णनिर्णेता चतुष्षष्टिकलानिधिः। चतुष्षष्टिमहासिद्धयोगिनी वृन्दवन्दितः। अष्टषष्टिमहातीर्थक्षेत्रभैरवभावनः। चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः। शतानन्तस्य तमखः शतपत्रायते क्षणः। शतानीकस्य तद्धृतः शतधारवरायुधः। सहस्रपत्रनिलयः सहस्रफणिभूषणः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः। फणामण्डलसाहस्रप। फणिराजकृतासनः। 10 सहस्रफणाभृत् फणिराजकृतासनः। 88 सहस्रौघमहर्षिस्तोत्रयन्त्रितः। महाकायो महात्माति चण्डिलश्चेष्टदो रसः। आधारश्च वेदमयो हेरम्बस्कन्दपूर्वजः। लक्षाधीशप्रियाधारो लक्षाधारमनोमयः। 4 लक्षजपप्रीतो 4 लक्षप्रकाशितः। 84 लक्षाणां जीवानां देह संस्थितः। कोटिसूर्यप्रतीकाशो कोटिचन्द्रांशु निर्मलः। कोटियज्ञप्रमथनो कोटियज्ञफलप्रदः। शिवा भवाद्यष्टकोटिविनायकधुरन्धरः। 7 कोटिमहामन्त्रमन्त्रितावयवद्युतिः। 33 कोटिसुरश्रेणी प्रणतपादुकः। अनन्तदेवता सेव्यः अनन्तशुभदायकः। अनन्तनामानन्तश्रीरनन्तानन्तसौख्यदः। इति श्रीगणपतिसहस्रनामस्तोत्रं सम्पूर्णम्। తాంబూలం, స్వామి వద్ద తాంబూలం ఉంచండి. పూగీ ఫల సమాయుక్తం నాగవల్లీదళైర్యుతం కర్పూరచూర్ణ సంయుక్తం తాంబూలం ప్రతిగృహ్యతాం ఇది తాంబూలం సమర్పయామి. సువర్ణ పుష్పం. సచ్చిదానంద విఘ్నేశ, పుష్కలాని ధనాని చ భూమ్యాం స్థితాని భగవన్ స్వీకురుష్వ వినాయక ఇది సువర్ణ పుష్పం సమర్పయామి.